नमस्काराः मित्राणि। सिद्धान्तकौमुद्याः तिङन्तप्रकरणे तत्रापि वादिप्रकरणे पाठेऽस्मिन् भवतां समेषां हार्दिकं स्वागतम् अस्ति। विगते पाठे निर्गदनद इति सूत्रं व्याख्यातं। गद धातोः रूपाणि तु ततः पूर्वमेव उक्तानि। अग्रे अद्य रद धातोः रूपाणि उच्यन्ते। रद विलेखने इति धातुः वर्तते। विलेखनं नाम भेदनम्। हिंदी भाषायां कुरेदना इति उच्यते क्रिया। तत्रापि र द इति ध्वनिः अस्ति। कुरेदना, अत्रापि र द इति ध्वनिः अस्ति। विलेखने अर्थे यह रद धातुः वर्तते। तस्य रूपाणि लटि, रदति, रदतः, रदन्ति, रदसि, रदथः, रदथ, रदामि, रराद, रदावः, रदामः। लिटि रराद, रेदतुः, रेदुः, रेदिथ, रेदथुः, रेद, रराद, ररद, रेदिव, रेदिम। एत्वाभ्यास लोपौ भवतः। हणलं विहाय प्रथम पुरुषैकवचनेन हणलि, उत्तम पुरुषैकवचने हणलि न भवति। अन्येषु प्रत्ययेषु अतः एक हल मध्ये नादेशादिर् लिटि इति सूत्रेण, सेटि थलि च सेटि इति सूत्रेण एत्वाभ्यास लोपौ भवतः। लुटि रदिता, रदितारौ, रदितारः, रदितासि, रदितास्थः, रदितास्थः, रदितास्मि, रदितास्वः, रदितास्मः। लिटि रदिष्यति, रदिष्यतः, रदिष्यन्ति, रदिष्यसि, रदिष्यथः, रदिष्यथ, रदिष्यामि, रदिष्यावः, रदिष्यामः। लोटि रदतु, रदतात्, रदतां, रदन्तु, रद, रदतात्, रदतं, रदत, रदानि, रदाव, रदाम। लङि अरदत्, अरदतां, अरदन्, अरदः, अरदतं, अरदत, अरदं, अरदाव, अरदाम। विधिलिङि रदेत्, रदेतां, रदेयुः, रदेः, रदेतं, रदेत, रदेयं, रदेव, रदेम। आशीर्लिङि रद्यात्, रद्यास्तां, रद्यासुः, रद्याः, रद्यास्तं, रद्यास्त, रद्यासं, रद्यास्व, रद्यास्म। लुङि अतो हलादिर्लघोः इति सूत्रेण उपधायाः अकारस्य वृद्धिर्भवति विकल्पेन। वृद्धिपक्षे अरादीत्, वृद्ध्यभावे अरदीत् एवं रूपद्वयं भवति। प्रथमं वृद्धिपक्षे अरादीत्, अरादिष्टाम्, अरादिषुः, अरादीः, अरादिष्टम्, अरादिष्ट, अरादिशम्, अरादिष्व, अरादिष्म। वृद्ध्य भाव पक्षे अरादीत्, अरादिष्टाम्, अरादिषुः, अरादीः, अरादिष्टम्, अरादिष्ट, अरादिशम्, अरादिष्व, अरादिष्म। लिङि अरादिष्यत्, अरादिष्यताम्, अरादिष्यन्, अरादिष्यः, अरादिष्यतम्, अरादिष्यत, अरादिष्यम्, अरादिष्याव, अरादिष्याम। एवं च अस्य धातुः रूपाणि सर्वेषु लकारेषु उक्तानि। अग्रे धातुः वर्तते णद अव्यक्ते शब्दे।
व्यक्तः यः शब्दः ध्वनिः मनुष्येतर प्राणिनां ध्वनिः अथवा वस्तूनां आहतजन्यो ध्वनिः तत्र अर्थे अयं धातुः वर्तते। धातौ उपदेशावस्थायाम् आदिः वर्णः अणकारः मूर्धन्यो वर्तते। तस्य मूर्धन्य अणकारस्य स्थाने दन्त्य नकारादेशं विधातुं सूत्रमस्ति। अणो नः पदद्वयं वर्तते। प्रथमं यत् पदम् अणः इति तत् अण इति व्यञ्जनमात्रात् षष्ठ्येकवचनान्तं। द्वितीयं यत् पदं नः इति तत् अकार सहित नकारात् न इति अकारान्तात् शब्दात् प्रथमैकवचनम्। अणः षष्ठ्येकवचनं नः प्रथमैकवचनं। धात्वादेः शः सः इति सूत्रात् धात्वादेः इति पदम् अनुवर्तनीयम्। तस्य अन्वयः अणः इत्यनेन सह भवति। तेन अर्थः भवति धातोः आदिः यः अणकारः तस्य स्थाने नः नकारादेशो भवति। यथा धात्वादेः शः सः इति सूत्रेण धातोः आदेः षकारस्य मूर्धन्यस्य स्थाने दन्त्यः सकारः आदेशो विहितः। तथैव अनेन सूत्रेण अणो नः इति सूत्रेण धातोः आदेः मूर्धन्यस्य अणकारस्य स्थाने दन्त्यः नकारः आदेशो विधीयते। यथा अणद इत्यत्र आदिः अणकारः वर्तते। तस्य स्थाने अणो नः इति सूत्रेण नकारादेशो भवति। नकारादेशे कृते धातुरूपं जायते नद। नद इति धातोः रूपं वक्तव्यम्। लटि लकारे नदति नदतः नदन्ति नदसि नदथः नदथ नदामि नदावः नदामः। लिटि लकारे ननाद नेदतुः नेदुः नेदिथ नेदथुः नेद ननाद ननद नेदिव नेदिम। लुटि नदिता नदितारौ नदितारः नदितासि नदितास्थः नदितास्थ नदितास्मि नदितास्वः नदितास्मः। लिटि नदिष्यति नदिष्यतः नदिष्यन्ति नदिष्यसि नदिष्यथः नदिष्यथ नदिष्यामि नदिष्यावः नदिष्यामः। लोटि नदतु नदतात् नदतां नदन्तु नद नदतात् नदतं नदत नदानि नदाव ननाद नदानि नदाव नदाम। लङि अनदत् अनदतां अनदन् अनदः अनदतं अनदत अनदं अनदाव अनदाम। विधिलिङि नदेत् नदेतां नदेयुः नदेः नदेतं नदेत नदेयं नदेव नदेम। आशीर्लिङि नद्यात् नद्यास्तां नद्यासुः नद्याः नद्यास्तं नद्यास्त नद्यासं नद्यास्व नद्यास्म। लुङि अतो हलादिर्लघोः इति सूत्रेण वृद्धिपक्षे अनादीत् अनादिष्टाम् अनादिषुः अनादिः अनादिष्टम् अनादिष्ट अनादिशम् अनादिष्व अनादिष्म। वृद्ध्यभाव पक्षे
अनदित अनदिष्टाम अनदिषुः अनदिः अनदिष्टम अनदिष्ट अनदिशम अनदिष्व अनदिष्म ऋङि अनदिष्यत अनदिष्यताम अनदिष्यन् अनदिष्यः अनदिष्यतम अनदिष्यत अनदिष्यम अनदिष्याव अनदिष्याम। धातु पाठे सर्वे धातवः अणोपदेशाः न सन्ति। केचन अणोपदेशाः सन्ति, केचन अणोपदेश भिन्नाः नकारादयः एव पठिताः सन्ति। तत्र किमर्थं केचन अणोपदेशाः केचन नोपदेशाः इति भेदः कृतः इत्यस्मिन् विषये तु पश्चाद् वक्तव्यं भेदफलम्। अणोपदेश नोपदेश भेदफलं पश्चात् वक्ष्यते। पूर्वम् इदं वक्तव्यं यत् अस्माभिः कथं ज्ञातव्यम् उपदेशे के धातवः अणोपदेशाः सन्ति के च नोपदेशाः सन्ति। ये अणोपदेशाः सन्ति तत्र अणुनः इति सूत्रं प्रवर्तते, ये नोपदेशाः सन्ति तत्र अणुनः इति सूत्रं न प्रवर्तते। इदं ज्ञानं कथं भवेत्? तादृशं किमपि वचनं कर्तव्यं येन झटिति एव अस्माकं बुद्धौ अयम् अर्थः स्थिरीभूतः स्यात् यत् अयं धातुः अणोपदेशः अस्ति, अयं च धातुः अणोपदेशो नास्ति अपितु नोपदेश एव वर्तते इति किञ्चित् वचनं कर्तव्यम्। येन अणोपदेश नोपदेश धातुओः भेदः स्पष्टो भवेत्। तदर्थं दयालुना आचार्येण ग्रंथकारेण अस्मासु अनुग्रहीतुं भेदः कृतः वर्तते। ये धातवः अणोपदेशाः न सन्ति तेषाम् एकत्र पाठः कृतः अस्ति। किमुच्यते आचार्यैः? अणोपदेशास्त्वनर्द नाटि नाथ नाद नंद नक् नृ नृतः। अणोपदेशाः सन्ति। के सन्ति अणोपदेशाः? अत्र ये परिगणिताः सन्ति तान् त्यक्त्वा अन्ये सर्वे नकारादयः धातवः उपदेशे णकारादयः सन्ति, अणोपदेशाः सन्ति। एतान् पठितान् विहाय अत्र ये धातवः पठिताः सन्ति ते अष्टौ सन्ति। तान् अष्टधातून् विहाय अन्ये सर्वे अणोपदेशाः एव सन्ति इति ज्ञातव्यम्। के अणोपदेशाः न सन्ति? उच्यते अनर्द नाटि नाथ नाद नंद नक् नृ नृतः। आदौ अशब्दः वर्तते, तस्य अन्वयः प्रत्येकेन धातुनः सह भविष्यति। तो हि द्वन्द्वादौ श्रूयमाणं पदं प्रत्येकेन संबध्यते। नर्दश्च नाटिश्च नाथ च नाद च नंद च नक्कश्च नृ इत्यस्य सौ न च नृत च एतेषां द्वन्द्वे कृते रूपं भवति किं? नंद नाटि नाथ नाद नंद नक् नृ नृतः। तस्य समस्तस्य पदस्य नया सह समासः अस्ति। न नंद नाटि नाथ नाद नंद नक् नृ नृतः इति
नर्द नाटी नाथ नंद नाद नंद नक्क नृंदितः अर्थात नर्दादि भिन्नाः ये धातवः नकारादयः सन्ति ते सर्वे उपदेशे णोपदेशाः णकारादयः सन्ति इति ज्ञातव्यम्। अष्टौ धातवः न सन्ति णोपदेशाः। के न सन्ति णोपदेशाः? प्रथमः वर्तते नर्द धातुः। नर्द धातुः अयमपि शब्दे अर्थे वर्तते। आगच्छति अग्रे अत्रैव भ्वादौ नर्द धातुः नर्द शब्दे नर्दति इति रूपं भवति। अयं णोपदेशः नास्ति। अग्रे अस्ति नाटी। नाटी इत्यनेन नियन्तो धातुः गृह्यते। चुरादि प्रकरणे नट धातुः अस्ति। चुरादौ धातुभ्यो स्वार्थे अणिज भवति। नट इति धातोः अणिचि प्रत्यये कृते सति सत्यापपास रूप वीणा तूल श्लोक सेना लोम त्वच वर्म वर्ण चूर्ण चुरादिभ्यो अणिच इति सूत्रेण नट धातोः अणिचि प्रत्यये कृते अनुबंध लोपे नट इ अणिच अणित्वात् तस्मिन् परे नटः उपधाया अकारस्य अत उपधाया इति वृद्धौ नाट इ सम्मेलने नाटी इति अण्यन्तो धातुः संजातः। नाटी इति ग्रहणेन द्वादिगणे पठितौ यौ द्वौ णट नृत्तौ इति धातुस्तः तयोर्ग्रहणम् अत्र नास्ति। अपितु चुरादिगणे पठितौ ण्यन्तौ यौ धातुस्तः एकः अस्ति नट अवस्पन्दने। अवस्पन्दनं नाम नाट्यम्। अपरः अस्ति नट भाषार्थः भाषायाम्। एतौ द्वौ धातु चुरादिगणे वर्तेते। तौ अत्र नाटी शब्देन गृह्येते। यौ णट नृत्तौ इति द्वौ धातु भ्वादिगणे पठितौ स्तः। एकः अस्ति भ्वाद्यन्तर घटादिगणे। भ्वादिगणान्तर्गतः घटादिगणः वर्तते। तद्गणान्तर्गतः णट नृत्तौ इति धातुः वर्तते। स धातुः णोपदेशः अस्ति। तस्य पर्युदासः अत्र नास्ति। घटादि गणात् पूर्ववर्ती एकः णट नृत्तौ इति धातुः वर्तते वादिगणे। सोऽपि अत्र न गृहीतोऽस्ति। ज्ञायते? णट नृत्तौ इति द्वौ धातु भ्वादिगणे वर्तेते। तयोर्ग्रहणम् अत्र नास्ति। अत्र कयोर्ग्रहणं वर्तते? चुरादिगण पठितौ यौ नट अवस्पन्दने इति धातुः एकः, नट भाषार्थः इति धातुः द्वितीयः। तयोः चुरादिभ्यो णिच् इति णिचि वृद्धौ नाट इति रूपं भवति। तयोर्ग्रहणम् अत्र वर्तते। अर्थात चुरादिगण पठितौ नट धातु णोपदेशौ न स्तः। भ्वादिगण पठितौ णट धातु णोपदेशौ स्तः। निर्णयो जातः। नाटी इत्यग्रे वर्तते नाथ नाद। भ्वादिगणे नात्री नाध्री याच्योपतापैश्वर्याशीषु इति पाठः वर्तते। गतौ एतौ धातु अस्माभिः पठितौ। याच्यायाम् उपतापे ऐश्वर्ये आशीषि च अर्थे एतौ धातु वर्तेते। यद्यपि एतौ आत्मने पदिनौ स्तः तथापि आशीषि नाथ इति वाच्यम् इति वार्तिकेन नाथ धातोः आशीषि एव अर्थे आत्मने पदं भवति।
अन्येषु अर्थेषु नाथ धातोः परस्मैपदम् एव भवति। अतः अर्थभेदात् नाथ धातुः आत्मनेपदी अपि अस्ति, परस्मैपदी अपि अस्ति। नाद धातुस्तु आत्मनेपदी एव वर्तते। नाथ नाद इत्यनन्तरं वर्तते नंद टुनादि समृद्धौ द्वादौ वर्तते। इति त्वात्नुमागमो भवति। टु अनुबन्धः अस्ति, इत्संज्ञायां लोपो भवति। नुमागमे कृते नंद इति धातुः जायते। अयम् अपि णोपदेशो नास्ति। नंद इत्यनन्तरम् अस्ति नक्क। नक्क नाशने चुरादिगणे वर्तते। अयम् अपि अणोपदेशः नास्ति। उपदेशे अपि नकारः एव वर्तते। नक्क इत्यनन्तरं वर्तते नृ। नृ नये दीर्घ ऋकारान्तः वर्तते धातुः। अयं क्रियादिगणे वर्तते। तेन नृणाति इति रूपं भवति। नये नीतौ अर्थे वर्तते, नयने अर्थे वर्तते। क्रियादिगण पठितः नृणाति इति रूपम् अस्य भवति। अयमपि धातुः णोपदेशो नास्ति। अनन्तरम् अष्टमः धातुः वर्तते नृत्। नृति गात्र विक्षेपे दिवादिगणे वर्तते। शन विकरणः नृत्यति इति रूपं भवति। एते अष्टौ धातवः णोपदेश भिन्नाः सन्ति। एतान् धातून् विहाय अन्ये सर्वे नकारादयः ये धातवः ते उपदेशावस्थायां णकारादयः सन्ति, णोपदेशाः सन्ति। तेषां णकारस्य णुणः इति सूत्रेण णत्वं नकारस्य अणकारस्य स्थाने नकारादेशः नत्वं भवति। प्रयोग देशे तु सर्वेषु धातुषु नकारः एव भवति। ये णोपदेशाः सन्ति तेषाम् अपि णकारस्य णुनः इति नत्वे कृते प्रयोग देशे नकारादय यथा अस्यैव णद अव्यक्ते शब्दे प्रयोगे णकारः वर्तते नहीं, कः वर्तते नकारः एव। नदति ननाद नदिता नदिष्यति नदतु अनदत नदेत नद्यात् अनादीत अनदीत अनदिष्यत् सर्वत्र नकारः एव अस्ति। ये णोपदेशाः न सन्ति तेषाम् अपि धातूनां प्रयोगदेशे नकारः एव भवति। तर्हि द्वितीयः प्रश्नः इदानीम् आगतः यत् किमर्थम् अयं भेदः कृतः। केचन अणोपदेशाः कृताः येषाम् णकारस्य णुनः इति सूत्रेण नत्वं क्रियते। अन्ये ये अत्र परिगणिताः अष्टधातवः ते नकारादयः पठिताः, अतः तेषां णुनः इति सूत्रेण आदेशो न विधीयते। अयं भेदः किमर्थः कृतः? यदा प्रयोग देशे सर्वेषां धातूनां नकारः एव श्रूयते। प्रश्नः अस्ति बुद्धौ किमर्थम् अयं णकारोपदेश नकारोपदेश भेदः? अस्य भेदस्य फलं किम्? तत् फलं वक्ष्यते ग्रन्थकारेण। उपसर्गादशमासेऽपि णोपदेशस्य इति सूत्रेण सूत्रस्य व्याख्यानं पश्चात् कुर्मः। तेन सूत्रेण किं भवति? ये धातवः णोपदेशाः सन्ति तेषां धातूनां यः णुनः इति सूत्रेण जातः नकारः तस्य नकारस्य स्थाने पुनः णकारादेशो भवति। कदा? उपसर्गस्थात् निमित्तात् परत्वे सति। यदा धातुरूपात् पूर्वं तादृशः उपसर्गः प्रयुज्यते यत्र णत्वस्य निमित्तं रेफो वर्तते। यथा प्र परा परि निर् दुर्। यद्यपि णत्वे कर्तव्ये दुरः उपसर्ग संज्ञा प्रतिषिध्यते, दुरः षत्वणत्वयोरुपसर्गत्व प्रतिषेधो वक्तव्यः इति वार्तिकेन।
निर इत्यस्य तु वर्तते। एतेभ्यः रेफघटितेभ्यः उपसर्गेभ्यः परः यः णोपदेशो धातुः तस्य धातोः नकारस्य णकारादेशः पुनः भवति। यथा प्रनदति, प्र इति उपसर्गे णत्व निमित्तं रेफः वर्तते, तस्मात् परः अकारः अट् वर्तते, अट्कुब्बाङ्गं व्यवायेपि इति व्यवधानेपि भवति। तस्य व्यवधानेपि नद इति यः णोपदेशो धातुः तस्य नकारस्य णकारादेशो भवति। किं रूपं भवति? प्रणदति। एवमेव णम धातुः वर्तते, णम प्रहुवत्वे शब्दे च नमति, तत्र प्र इति उपसर्गयोगे प्रनमति। अत्रापि उपसर्गात् परस्य प्र इत्यस्मात् परस्य नम धातोः नकारस्य णोपदेश कारणात् णत्वं भवति। किं रूपं जायते? प्रणमति। परि उपसर्गे परिणमति। प्रणामः, अत्रापि प्र इत्यस्मात् परः यः नम धातुः तस्य नकारस्य णत्वं। प्रणतिः, अत्रापि प्र इत्यस्मात् परः नम धातुः वर्तते, नम धातोः क्तिनि नति इति रूपं, तत्रापि नकारस्य णत्वं भवति। परिणामः, परिणतिः, एतु सर्वेषु प्रयोगेषु उपसर्गाद समासे पीणोपदेशस्य इति सूत्रेण नकारस्य णत्वं भवति। कदा भवति? यदा अयं धातुः णोपदेशः अस्ति तदैव भवति। यदि णोपदेशो न स्यात् तर्हि प्र परा परि इत्यादिभ्यः उपसर्गेभ्यः परेषाम् एतेषां णोपदेशानां धातूनां णद णम इत्यादीनां नकारस्य णत्वं न भवेत्। एवमेव णोपदेशेषु धातुषु णीय प्रापणे धातुः अस्ति, णीय प्रापणे, तस्यापि नकारस्य णत्वं भवति। नयति प्र इति उपसर्गयोगे प्रणयति, प्रणयः, परिणयः, एतेषु प्रयोगेषु नकारस्य णत्वं भवति। कुतः? यतोहि णि धातुः णोपदेशः अस्ति। एवमेव णु स्तुतौ नौति प्रनौति णत्वे प्रणौति। नुद प्रेरणे तुदादिः नुदति प्रनुदति नकारस्य णत्वं प्रणुदति। एवमेव अन्येषामपि धातूनां ये ये णोपदेशाः सन्ति तेषां तेषां धातूनां प्रपराय परि इत्यादिभ्यः उपसर्गेभ्यः परेषां नकारस्य णत्वं भवति। इदं फलं णोपदेशस्य। ये णोपदेशाः न सन्ति तेषां नकारस्य णत्वं न भवति। ये अत्र परिगणिताः नन्द प्रनन्दति अत्र णत्वं न भवति। नाटी प्रनाटयति अत्र णत्वं न भवति। नाथ प्रनाथते अथवा प्रनाथति, नाद प्रनाधते, एतेषु णत्वं न भवति। नक् नन्द प्रनन्दति णत्वं न भवति। नक् प्रनक्कयति अत्र णत्वं न भवति। नृ प्रनृणाति णत्वं न भवति। नृत् प्रनृत्यति णत्वं न भवति। ये णोपदेशाः न सन्ति तेषां नकारस्य उपसर्गस्थात् निमित्तात् परत्वे सत्यपि णत्वं न भवति। ये णोपदेशाः सन्ति तेषां भवति। उदाहरण पूर्वकं सर्वं स्पष्टीकृतम्। नाटेर् दीर्घारहस्य पर्युदाशात् घटादिर्णोपदेश एव उक्तमेव। नाटि इति दीर्घ विशिष्टस्य ग्रहणम् अस्ति, तेन यस्य दीर्घः भवति णिचि परे उपधा वृद्धिर्भवति सः चौरादिकः धातुः एव अत्र गृह्यते, न तु भ्वाद्यन्तर्गतः यः घटादिगणः तद्गणे पठितः यः अणट नृत्तौ तस्य ग्रहणम् यः नास्ति स तु णोपदेश एव वर्तते। अतः तस्य प्रणटति इति रूपं भविष्यति। नटति प्र इत्युपसर्गयोगे णत्वे प्रणटति। चौरादिकस्य न भविष्यति।
प्रनाटयति। एवं तवर्ग चतुर्थांत नाधतेर नृनन्द्योश्च केचिन्नोपदेशताम् आहुः। केचित् आचार्याः वदन्ति यत् नाद धातुः अणोपदेशः वर्तते। नोपदेशः अत्र नोपदेशे पठितः, अणोपदेश भिन्नः। नोपदेशः अस्ति कः? नाद धातुः। किन्तु केषाञ्चित् आचार्याणां मतेन नाद धातुः अणोपदेशः वर्तते। एवमेव नृ धातुः अपि अणोपदेशः, नन्द धातुः अपि अणोपदेशः। एवं च त्रयाणां धातूनाम् अणोपदेशता उक्ता। तर्हि अणोपदेश भिन्नाः पञ्चैव धातवः अवशिष्टाः केषाञ्चित् मतेन, परन्तु ग्रन्थकारस्य मतं यत् एते अष्टौ धातवः अणोपदेश भिन्नाः सन्ति। किञ्च धातुपाठे अन्येपि त्रयः धातवः सन्ति ये अणोपदेशाः न सन्ति। अत्र अष्टौ परिगणिताः, एतेभ्यः भिन्नाः त्रयः अन्ये धातवः सन्ति। नल धातुः चुरादौ भाषार्थः, निवास आच्छादने चुरादौ, निष्क परिमाणे चुरादौ एव। त्रयोपि धातवः चुरादौ एव पठिताः सन्ति। एते त्रयः अपि अणोपदेशाः न पठिताः सन्ति, अपितु नकारादयः एव पठिताः सन्ति इति अधिकं ज्ञातव्यम्। भवतु अणोपदेश नोपदेश उभयोः धात्वोः फलं ज्ञातं। ये अणोपदेशाः तेषाम् उपसर्गस्थात् निमित्तात् परस्य नकारस्य णत्वं भवति। ये अणोपदेशाः न सन्ति तेषां नकारस्य णत्वं न भवति। अत्र यः धातुः नद अव्यक्ते शब्दे सः अणोपदेशः वर्तते। अतः नदति इत्यादिषु रूपेषु प्र इत्यादीनाम् उपसर्गाणां प्रयोगे कृते प्रणदति, प्रणनाद, प्रणदिता, प्रणदिष्यति, प्रणदतु इत्यादिषु किं भवति? नकारस्य अणत्वं भवति। अणत्व विधायकं सूत्रम् अग्रे व्याख्यास्यते अग्रिमे पाठे। इदानीम् अत्रैव पाठविरामो भवतु। ओम शांति शांति शांति।